बोधाद्भो निमग्ननिशमूर्तये साङ्गोपागामिदं स्नानं कल्पयामि प्रसीद मे शुद्धोदकं शुद्ध गङ्गाजलं समर्पयामि। हरः ॐ अनादिशाश्वतं शान्तं चैतन्यं चित्स्वरूपकं चिदङ्गं वृषभाकारं चिद्भस्मलिङ्गधारणं भस्मं धारयामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। श्रीगुरो बसवलिंगाय नमः। श्रीगुरो चन्नबसवेश्वराय नमः। अत भस्मं मृत्युञ्जय महामन्त्रस्य भस्मं धारयामि। ॐ परमानन्दसौरभ्यं परिपूर्णादिगन्धरं गृहाणां परमं गन्धं कृपया परमेश्वर दिव्या परिमळगन्धं समर्पयामि। गन्धद्वारां दुरादर्शां नित्यपष्टां करेषिणीम् ईश्वरीगुं सर्वभूतानां ताम्योपक्वे श्रियं दिव्यपरिमळगन्धं समर्पयामि। ॐ कुङ्कुमं काञ्चनं दिव्यां कामिन्यां कामासम्भवं कुङ्कुमेनाशदशम्भो अदशान्तिं प्रयश्च मे कुङ्कुमं पूजयामि। त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणं बिल्वपत्राणि समर्पयामि। ॐ तुरीयवनसम्भूतं नानागुणसमन्वितम् आनन्दसौरभं पुष्पं घोषितामिदमुत्तमं नानाविधपरिमळपुष्पैः पूजयामि। अक्षतां धवलां दिव्यां स्थिलतण्डुलां मिश्रितान् अर्पयामि महाभक्त्या प्रसीद परमेश्वर। अलङ्करणक्षतां समर्पयामि। आयनेते परायणे दूर्वार्वन्दपुष्पिणे हृदाश्च पुण्डरीकाणि समुद्रश्च गृहाय मे अलङ्करणक्षतां समर्पयामि। दूरसी दूर्वदूरन्दं दूरदं योऽस्मां दूरजितं दूर्वयं वयं दूर्वामां धूपमाग्रापयामि। अत दीपं दर्शयामि। स्वप्रकाशमहादेवा सर्वान्तस्तिमिरापः सभायाभ्यन्तरं ज्योतिर्दीपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि दीपं दर्शयामि। आगमातन्तु देवानां गमनातन्तु रक्षतां कुरुते घण्टारवं भक्त्या सर्ववर्णमालाञ्छनं घण्टानादं कृत्वा कुसुमाक्षितां गृहीत्वा कर्पूरगौरं करुणावतारं संसारभारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। कर्पूरदीपं दर्शयामि घण्टानादं श्रावयामि। हरः ॐ नैवेद्यां षड्रसोपेतं नानाभक्ष्यसमन्वितं दधिक्षीरघृतोपेतं नैवेद्यां प्रतिगृह्यतां शर्करोदकेन द्राक्षाफलं नैवेद्यं समर्पयामि। ॐ ताम्बूलं करिष्ये भोगीफलश्च कर्पूरैनागवल्लेदलैरुतां कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यतां परिणो रुद्रस्य चूर्णक्तु परिद्वेषस्य दुर्विधिरगायोः अवस्थिरामगवद्भ्यस्तनस्त्वमीडस्त्वकायतन्यायं मृडया भोगीफलताम्बूलं समर्पयामि। हिरण्यरूपस्य हिरण्यसुन्दरपानपासे हिरण्यवर्णः हिरण्यात्परयोने निषिद्या हिरण्यदादत्तनमस्मै सुवर्णापुष्पात् दक्षिणां समर्पयामि। ॐ प्रकृष्टापापनाशाय प्रकृष्टाफलशुद्धये प्रदक्षिणं करोमीशा प्रसीद बसवेश्वर इति शिरसा प्रदक्षिणा नमस्कारं करोमि।